इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। केन्द्रीय गृहमन्त्री श्री अमित शाह राजस्थानस्य जोधपुरे सीमासुरक्षाबलस्य षष्ठीतमे स्थापनादिवसस्य उत्सवे निजसम्बोधने सीमासुरक्षाबलस्य भूमिकायाः प्रशंसाम् अकरोत्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य बहरीन देशे मनामा वार्तायां भागम् अभजत्। उत्तराखण्डे अद्यारभ्य चारधाम यात्रा समारब्धा, यत्र भक्ताः चतुर्षु पवित्रधामसु शिशिरनिवासस्थानानां भ्रमणं करिष्यन्ति। विद्रोहिभिः अद्य सीरिया देशस्य राजधान्यां दमिश्कोपरि नियन्त्रणं विहितम्। राष्ट्रपतिः बशर अल असद इत्येषः देशं परित्यज्य अज्ञातस्थाने पलायितः। अपि च एडिलेड ओवल क्रीडाङ्गणे प्रचाल्यमाणायां बॉर्डर गवास्कर ट्रॉफी क्रीडायाः द्वितीय क्रिकेट निकष स्पर्धायाम् ऑस्ट्रेलिया दलेन भारतदलं 10 पराजितम्। अथ वार्ताः विशदीकृत्य। केन्द्रीय गृहमन्त्री श्री अमित शाहः राजस्थानस्य जोधपुरे सीमासुरक्षाबलस्य षष्ठीतमे स्थापनादिवसस्य उत्सवे निजसम्बोधने सीमासुरक्षाबलस्य भूमिकायाः प्रशंसाम् अकरोत्। सः अवदत् यत् सीमासुरक्षायां छद्ममुद्राम् आदानं प्रदानं निवारयितुं वामपक्षीय उग्रवादस्य निवारणे च सीमासुरक्षाबलस्य भूमिका प्रशंसनीया अस्ति। अनेक अभियानों में हर साल की भांति 2024 में भी आपने जाली मुद्रा, नारकोटिक्स, घुसपैठ और वामपंथी उग्रवाद के सामने लड़ने का और पराक्रम करने का आपका रिकॉर्ड बरकरार रखा है और ये सारे काम आप इतनी चुस्तता से अनेक सालों तक करते रहे। श्री शाह महोदयः देशस्य प्रथमा रक्षापङ्क्तिमालक्ष्य षड्दशक सेवायाः कृते बीएसएफ इति सीमासुरक्षाबलस्य प्रशंसाम् अकरोत्। असौ अस्य सैन्यबलस्य साहसं, शौर्यं, त्यागं च प्रकाशितवान्। असौ 65-ऊनविंशतिशतमवर्षात् पूर्वपश्चिमसीमयोः सुरक्षायां बीएसएफ इत्यस्य महत्वपूर्णां भूमिकां स्वीकृतवान्। 6 दशकों से साहस, शौर्य, बलिदान, इसके बल पर ही आपने देश के फर्स्ट लाइन ऑफ डिफेंस को उसका बिरुद प्राप्त करने का काम किया है। वहां पर आने वाली सभी चुनौतियों को पार कर देश की सुरक्षा की प्रथम पंक्ति को मजबूत करने का काम मेरे बीएसएफ के जवानों ने किया है। गृहमन्त्री उक्तवान् यत् देशस्य सीमासुरक्षा नीतिः बहुवर्षेभ्यः अस्पष्टा आसीत्, परञ्च प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे अस्मिन् महत्वपूर्णानि परिवर्तनानि जातानि। सः अवदत् यत् सीमा संरचनायाः सुदृढीकरणे सर्वकारेण ध्यानं प्रदत्तं, यस्य कृते प्रतिवर्षम् आयव्ययकस्य प्रावधानं क्रियते। अर्धसैन्यबलानां कल्याणाय अपि सर्वकारेण अनेकाः पदक्षेपाः उत्थापिताः सन्ति। अस्मिन्नेव गृहमन्त्रिणा अमितशाहेन पथचलनस्य निरीक्षणं कृत्वा बीएसएफ कार्मिकेभ्यः उत्तमसेवायै वीरतापुरस्काराः, सैन्यसेवापुरस्काराः चापि प्रदत्ताः। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य बहरीन देशे मनामा वार्तायां भागम् अभजत्। विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण मनामा वार्तायां पश्चिम एशियामालक्ष्य भारतस्य व्यापकनीतिः प्रकाशिता। एतस्मिन् तेन भारतस्य आर्थिक सामरिक हितानां महत्वोपरि बलं प्रदत्तम्। वार्तायाः समापनसत्रे प्रवदता डॉक्टर जयशंकरेण विज्ञापितं यत् भारत खाड़ी सहयोग परिषद ईरान इराकयोः साकं 80-100 बिलियन डॉलर मितात्मकः वार्षिक व्यापारः करोति। डॉक्टर जयशंकरः कतर यात्रायाः समाप्त्यनन्तरं स्वीय यात्रायाः द्वितीयचरणे गतरात्रौ बहरीन देशस्य मनामा नगरे सम्प्राप्तवान्। बहरीनस्य विदेशमन्त्रिणा डॉक्टर अब्दुल्लातीफ बिन राशिद अल जायनी इत्यमुना तस्य स्वागतमपि विहितम्। अन्ताराष्ट्रिय सामरिक अध्ययन संस्थानेन समायोजिता इयं मनामा वार्ता पश्चिम एशिया क्षेत्रेषु सुरक्षा प्रकरणानि अधिकृत्य चर्चायाः कश्चन प्रमुखः मञ्चः वर्तते।
अनेन महत्वपूर्ण क्षेत्रीय समाह्वानानां समाधानार्थं विश्वस्य उच्चस्तरीय नीतिनिर्मातारः विशेषज्ञाश्च एकत्रिताः भवितुम् अर्हन्ति। उत्तराखण्डे अद्यारभ्य चारधाम यात्रा समारब्धा, यत्र भक्ताः चतुर्षु पवित्रधामसु शिशिरनिवासस्थानानां भ्रमणं करिष्यन्ति। मुख्यमन्त्री पुष्कर सिंह धामी अद्य रुद्रप्रयागमण्डलस्य उखीमठस्य ओंकारेश्वर मन्दिरस्य आधिकारिकरूपेण उद्घाटनं कृतवान्, यत्र शिशिरऋतौ भगवतः केदारनाथस्य मूर्तिः प्रतिष्ठितः वर्तते। अस्मिन् अवसरे मुख्यमन्त्री शिशिर चारधाम यात्राम् आचरतां तीर्थयात्रिकाणां सौविध्यं वर्धनार्थं सर्वकारस्य प्रतिबद्धतायाः उपरि बलं प्रदत्तवान्। जो शीतकालीन यात्रा प्रारंभ हो रही है वो सफल हो, सबका उसमें सहयोग मिले, आने वाले हमारे सभी श्रद्धालु, तीर्थयात्री, पर्यटक, उनकी यात्रा भी सुगम हो। हम लगातार प्रयास कर रहे हैं कि शीतकालीन प्रवास के दृष्टि से हर सुविधा जो यहाँ हो सकती है वो हम करें। तो मैं सभी से आह्वान करता हूँ कि आए उत्तराखंड और हमारे सभी क्षेत्रों को देखें। गतसायं रुद्रप्रयागे अन्यस्मिन् कार्यक्रमे मुख्यमंत्री घोषितवान् यत् राज्य सर्वकारः शीतकालीन तीर्थयात्रायाः प्रचारार्थम् अधिकारिभ्यः मार्गदर्शिकां प्रददाति। अनेन माध्यमेन क्षेत्रे आध्यात्मिक पर्यटनं वर्धिष्यति, सममेव भक्ताः उत्तराखण्डस्य शीतकालीन दृश्यानाम् आकर्षणस्य च अनुभवम् अपि करिष्यन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः राजस्थानस्य हरियाणायाश्च यात्रां विधास्यति। श्रीमोदी प्रातः जयपुरनगरे गमिष्यति, यत्र सः राइजिंग राजस्थान वैश्विक शिखर सम्मेलनस्य उद्घाटनमपि करिष्यति। अवसरेऽस्मिन् सः तत्र उपस्थितजनानपि सम्बोधयिष्यति। मध्याह्ने सः हरियाणायाः पानीपत क्षेत्रे बीमा सखी योजनायाः शुभारम्भं विधास्यति। इयं योजना 18 वर्षात् 70 वयोवर्गीयानां महिलानां सशक्तीकरणार्थं निर्मिता अस्ति। कार्यक्रमावधौ प्रधानमन्त्री हरियाणायाः करनाल क्षेत्रे महाराणा प्रताप बागवानी विश्वविद्यालयस्य मुख्य परिसरस्य आधारशिलामपि स्थापयिष्यति। विद्रोहिभिः अद्य सीरिया देशस्य राजधान्यां दमिश्कोपरि नियन्त्रणं विहितम्। वार्ताहरानुसारं तत्रत्यः राष्ट्रपतिः बशर अल असद इत्येषः देशं परित्यज्य अज्ञातस्थाने पलायितः। विद्रोहिभिः द्विसप्ताहादपि अल्पसमये 4 नगराणि अधिकृतानि। सीरिया देशस्य प्रधानमन्त्रिणा मोहम्मद गाजी अल जलाली इत्यमुना कथितं यत् सः शान्तिपूर्णरीत्या विपक्षिभ्यः प्रशासनं दातुं सन्नद्धः वर्तते। विद्रोहिदलेन प्रोदीरितं यत् असद शासनस्य पतनेन सीरिया देशे अन्धकारमय युगस्य अन्तः नूतनयुगस्य च समारम्भः भविष्यति। भारतीय ऋतुविज्ञान विभागेन अद्य असम, मेघालय, नागालैंड, मणिपुर, मिजोरम, त्रिपुरादिषु चिररात्रौ प्रातःकाले च प्रगाढ तुषारावरणम् अनुमानितम्। श्वः यावत् पंजाब, हरियाणा, चण्डीगढ़, झारखण्ड, सिक्किम, पश्चिम बंगालेषु च एतादृशी स्थितिः एव अनुमानिता। सहैव आगामि दिवसद्वयं यावत् पंजाबस्य, हरियाणायाः, चण्डीगढ़स्य च केषुचित् स्थलेषु वृष्टिः अपि सम्भाव्यते। एडिलेड ओवल क्रीडाङ्गणे प्रचाल्यमाणायां बॉर्डर गवास्कर ट्रॉफी क्रीडायाः द्वितीय क्रिकेट निकष स्पर्धायाम् ऑस्ट्रेलिया दलेन भारत दलं 10 स्तोभैः पराजितम्। एतेन विजयेन उभयोः 5 क्रीडा शृङ्खलायाम् एकमेकं द्वन्द्वं विजेत्य समम् अधिगतौ। हॉकी क्रीडायां कनिष्ठ महिला एशिया चषक स्पर्धा अद्यारभ्य ओमान देशे मस्कट इति नगरे समारभते। इयं प्रतिस्पर्धा भारतीय समयानुसारं रात्रौ 8:30 समारप्स्यते। अस्यां स्पर्धायां 10 दलानि प्रतिभागं कुर्वन्ति। प्रथम ए वर्गे भारतीय दलस्य सामुख्यम् अद्य बांग्लादेशेन सह भविष्यति। तत्रैव स्पर्धायाम् अग्रे कोरिया, जापान, चीन, ताइपे, हांगकांग, श्रीलंका इति देशैः सह अपि भविष्यति। इति वार्ताः।